ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। बृहदारण्यकोपनिषत्। ॐ उषा वा अश्वस्य मेध्यस्य शिरः सूर्यश्चक्षुर्वातः प्राणो व्यात्तमग्निर्वैश्वानरः संवत्सर आत्मा श्वस्य मेध्यस्य द्यौः पृष्ठमन्तरिक्षमुदरं पृथिवी पाजस्यं दिशः पार्श्वे अवान्तरदिशः पर्शव ऋतवोऽङ्गानि मासाश्चार्धमासाश्च पर्वाण्यहोरात्राणि प्रतिष्ठा नक्षत्राण्यस्थीनि नभो वामागं सान्योऽध्यगं सिकतास्सिन्धवो गुदाय कृच्छ्रो मानश्च पर्वता ओषधयश्च वनस्पतयश्च लोमान्युद्यन्पूर्वार्धो निम्लोचन् जघनार्धो यद्विजृम्भते तद्विद्योतते यद्विधूनुते तस्तनयति यन्मेहति तद्वर्षति वागेवास्य वाक् अहर्वा अश्वं पुरस्तान्महिमानन्वजायत तस्य पूर्वे समुद्रे योनिरात्रिरेनं पश्चान्महिमान्वजायत तस्यापरे समुद्रे योनिरेतौ वा अश्वं महिमानावभितः सम्बभूवतुर्हयो भूत्वा देवानवहत्वाजि गन्धर्वानर्वासुरानश्वो मनुष्यान् समुद्रैवास्य बन्धुः समुद्रो योनिः नैवेह किञ्चन्नाग्रासीन्मृत्यो नैवेदमावृतमासीदशनायया शनाया हि मृत्युस्तन्मनो पुरुतान्मन्वीयास्यामिति सोऽर्चन्नाचरत्तस्यार्चत आपो जायन्तार्चते वै मेकमभूदिति तदेवार्कस्यार्कत्वम् कगुंह वा अस्मै भवति य एवमेतदर्कस्यार्कत्वं वेद आपो वा अर्कस्तद्यदपागंशर आसीत् तत्समहन्यत सा पृथिव्यभवत् तस्यामश्राम्यत्तस्य श्रान्तस्य तप्तस्य तेजोरसो निर्वर्तताग्निः स त्रेधात्मानं व्यकुरुतादित्यं तृतीयं वायुं तृतीयगं स एष प्राणस्त्रेधा विहितस्तस्य प्राचीदिक्षिरोऽसौ चासौ चेर्मावस्थास्य प्रतीचीदिक्पुच्छमसौ चासौ च सख्यौ दक्षिणा चोदीची च पार्श्वे द्यौः पृष्ठमन्तरिक्षमुदरमियमुरः स एषोऽप्सु प्रतिष्ठितो यत्र क्व चैति तदेव प्रतितिष्ठन्त्येवं विद्वान् सोऽकामयत द्वितीयो म आत्मा जायेतेति स मनसा वाचं मिथुनगं समभवदशनाया मृत्युस्तद्रेत आसीत् तद्यद्रेत आसीत् स संवत्सरो भवन्नः पुरा ततः संवत्सर आसतमेतावन्तं कालमबिभर्यान्वा यावान् संवत्सरस्तमेतावतः कालस्य परस्तादसृजत तं जातमभिव्याददात् स भाणकरोत्सैव वाग्भवत्
ऐक्षत यदि वा इममभिमगंस्येकनीयोन्नं करिष्यति स त्वया वाचा तेनात्मनेदगं सर्वमसृजत यदिदं किञ्चर्चो यजुगंषि सामानिच्छन्दागंसि यज्ञान् प्रजाः पशून्स यद्यदेवासृजत तत्तदत्तुमध्रियत सर्वं वा अत्तीति तददितेरदितिगत्वगं सर्वस्यैतस्यात्ता भवति सर्वमस्यान्नं भवति य एवमेतददितेरदितित्वं वेद सोकामयत भूयसा यज्ञेन भूयो यजेयेति सोऽश्रमत्सतपोतप्यत तस्य श्रान्तस्य तप्तस्य यशो वीर्यमुदक्रामत्प्राणा वै यशो वीर्यम् तत्प्राणेषूत्क्रान्तेषु शरीरगं श्वैतुमध्रियत तस्य शरीरम् एव मनासीत् सोकामयत मेध्यं मैदगं स्यादात्मन्यनेन स्यामिति ततोऽश्वस्समभवद्यदश्वत्तन्मेध्यमभूदिति तदेव श्वमेधस्याश्वमेधत्वमेषः वा अश्वमेधं वेद य एनमेवं वेद तमनवरुध्यैवामन्यत तगं संवत्सरस्य परस्तादात्मना लभत पशून् देवताभ्यः प्रत्यौहतस्मात् तत् सर्वदैवत्यं प्रोक्षितं प्राजापत्यमालभन्त एषः वा अश्वमेधो य एष तपति तस्य संवत्सर आत्मायमग्निरर्कस्तस्येमे लोका आत्मानस्तावेतावर्काश्वमेधौ सो पुनरेकैव देवता भवति मृत्युरेवाप पुनर्मृत्युं जयति नैनं मृत्युराप्नोति मृत्युरस्यात्मा भवत्येतासां देवतानामेको भवति द्वयाः प्राजापत्या देवाश्चासुराश्च ततः कानीयसा एव देवा जायसा असुरास्तेषु लोकेष्व स्पर्धन्तेह तेह देवा ऊचुर्हन्तासुरानज्ञा उद्गीथेनात्ययामीति तेह वाचमोचुस्त्वं न उद्गायेति तथेति तेभ्यो वागोदगायद्भ्यो वाचि भोगस्तं देवेभ्य आगायद्यत्कल्याणं वदति तदात्मने ते विदुरनेन वैन उद्गात्रात्येषन्तीति तमभिद्रुत्य पाप्मना विध्यंस यः स पाप्मा यदेवेदमप्रतिरूपं वदति स एव स पाप्मा अथः प्राणमोचुस्त्वं न उद्गायेति तथेति तेभ्यः प्राण उदगायद् यः प्राणे भोगस्तं विदेवेभ्य आगायत्कल्याणं जिघ्रति तदात्मने ते विदुरनेन वैन उद्गात्रात्येषन्तीति तमभिद्रुत्य पाप्मना विध्यंस यः स पाप्मा यदेवेदमप्रतिरूपं जिघ्रति स एव स पाप्मा अथः चक्षुरुचुस्त्वं नोद्गायेति तथेति तेभ्यश्चक्षुरुदगायद् यश्चक्षुषी भोगस्तं देवेभ्य आगायद् यत्कल्याणं पश्यति तदात्मने ते विदुरनेन वैन उद्गात्रात्येषन्तीति तमभिद्रुत्य पाप्मना विध्यंस यः स पाप्मा यदेवेदमप्रतिरूपं पश्यति स एव स पाप्मा
अथ श्रोत्रमुचुस्त्वं न उद्गायेति तथेति तेभ्यः श्रोत्रमुदगायद्यः श्रोत्रे भोगस्तं देवेभ्य आगायद्यत् कल्याणगं शृणोति तदात्मने ते विदुरनेन वैन उद्गात्रात्यश्यन्तीति तमभिद्रुत्य पाप्मना विध्यंस यस्य पाप्मा यदेवेदमुप्रतिरूपकं शृणोति स एव स पाप्मा अथ मन ऊचुस्त्वं नोद्गायेति तथेति तेभ्यो मनोदगायद्यो मनसि भोगस्तं देवेभ्य आगायद्यत् कल्याणगं सङ्कल्पयति तदात्मने ते विदुरनेन वैन उद्गात्रातिष्ठन्तीति तमभिद्रुत्य पाप्मना विध्यंस यस्य पाप्मा यदेवेदमप्रतिरूपकं सङ्कल्पयति स एव स पाप्मैवमु खल्वेता देवता पाप्मभिरूपासु जन्नेवमेनाः पाप्मना विध्यन् अथ हेममासन्यं प्राणमुचुस्त्वं न उद्गायेति तथेति तेभ्य एष प्राण उदगायत्ते विदुरनेन वैन उद्गात्रात्यश्यन्तीति तमभिद्रुत्य पाप्मना विव्यत्संस यथाश्मानमृत्वा लोष्टो विध्वंसेत्तैवगं हैव विध्वगं समाना विश्वञ्चो विनेशुस्ततो देवा अभवन् परासुराभवत्यात्मना परास्य द्विषन् भ्रातृव्यो भवति य एवं वेद तेहोचुः क्वनु सोऽभूद्यो न इत्थमसक्तेत्ययमास्येन्तरीति यो सोऽयास्याङ्गिरसोऽङ्गानागंहिरसः सा वा एषा देवता दूर्नाम दूरगं यस्या मृत्युर्दूरगं हवास्मान् मृत्युर्भवति य एवं वेद सा वा एषा देवतैतासां देवतानां पाप्मानं मृत्युमपहत्य यत्रासां दिशामन्तरस्तद्गमयाञ्चकार तदासां पाप्मनो विन्यदधात् तस्मान्न जनमीयान्नान्तमीयान्नेत् पाप्मानं मृत्युमन्ववायानीति सा वा एषा देवतैतासां देवतानां पाप्मानं मृत्युमपहत्याथैना मृत्युमत्यवहत स वै वाचमेव प्रथमामत्यवहत्सा यदा मृत्युमत्यमुच्यत सोऽग्निरभवत्सोऽयमग्निः परेण मृत्युमतिक्रान्तो दीप्यते अथ प्राणमत्यवहत्स यदा मृत्युमत्यमुच्यत स वायुरभवत्सोऽयं वायुः परेण मृत्युमतिक्रान्तः पवते अथ चक्षुरत्यवहत्तद्यदा मृत्युमत्यमुच्यत सादित्यो भवत्सोऽसा वादित्यः परेण मृत्युमतिक्रान्तस्तपति अथ श्रोत्रमत्यवहत्तद्यदा मृत्युमत्यमुच्यत तादिशो भवगंस्ता इमादिशः परेण मृत्युमतिक्रान्ताः अथ मनोत्यवहत्तद्यदा मृत्युमत्यमुच्यत स चन्द्रमा अभवत्सोऽसौ चन्द्रः परेण मृत्युमतिक्रान्तो भात्येवगं हवायेनमेषा देवता मृत्युमतिवहति य एवं वेद अथात्मनेनाद्यमागायद्यद्धि किञ्चान्नमद्यते नेनैव तदद्यत इह प्रतितिष्ठति ते देवा अब्रुवन्नेतावद्वा इदगं सर्वं यदन्नं तदात्मन आगासीरनुनोऽस्मिन्नन्नावजस्वेति ते वै माभिः संविशन्तेति तथेति तगं समन्तं परिण्यविशन्त तस्माद्यदनेन्नान्नमत्
भक्ति तेनैतास्तृप्यन्ते वगं हवायेन गं स्वाम् अभिसंविशन्ति भर्ता स्वानागं श्रेष्ठः पुरा एता भवत्यन्नादोऽधिपतिर्य एवं वेद यौ हैवं विदगं स्वेषु बुभूषति न हैवालं भार्येभ्यो भवत्यथ य एवैतमनुभवति यो वैतमनु भार्यान् बुभूषति स हैवालं भार्येभ्यो भवति सूयास्य आङ्गिरसोऽङ्गानागं हि रसः प्राणो वा अङ्गानागं रसः प्राणो हि वा अङ्गानागं रसस्तस्माद्यस्मात् कस्माच्चाङ्गात् प्राणः उत्क्रामति तदेव तच्छुष्यत्येष हि वा अङ्गानागं रसः एष एव बृहस्पतिर्वाग्वै बृहति तस्या एष पतिस्तस्मादु बृहस्पतिः एष एव ब्रह्मणस्पतिर्वाग्वै ब्रह्म तस्या एष पतिस्तस्मादु ब्रह्मणस्पतिः एष एव सामवाग्वै सामेश सा चामश्वेति तत्साम्नः सामत्वं यद्वेव समः प्लुषिणा समो मशकेन समो नागेन समः एभिस्त्रिभिर्लोकैः समो नेन सर्वेण तस्माद्वेव सामाश्नुते साम्नः सायुज्यगं सलोकतां य एवमेतत्सामवेद एष वा उद्गीथस्थः प्राणो वा उत्प्राणेन हीदगं सर्वमुत्तब्धं वागेव गीथोच्च गीथा चेति स उद्गीथः तद्धापि ब्रह्मदत्तश्चैकितानेयो राजानं भक्षयन्नुवाचायं त्यस्य राजा मूर्धानं विपातयताद्यदितो यास्य आङ्गिरसोऽन्येनोदगायदिति वाचाश्च ह्येव स प्राणेन चोदगायदिति तस्य हैतस्य साम्नो यस्त्वं वेद भवति हास्य स्वं तस्य वै स्वर एव स्वं तस्मादार्त्विज्यं करिष्यन् वाचि स्वरमिच्छेत तया वाचा स्वरसम्पन्नयार्त्विज्यं कुर्यात् तस्माद्यज्ञे स्वरवन्तं दिदृक्षन्त एवाथो यस्य स्वं भवति हास्य स्वं य एवमेतत्साम्नः स्वं वेद तस्य हैतस्य साम्नो यः सुवर्णं वेद भवति हास्य सुवर्णं तस्य वै स्वर एव सुवर्णं भवति हास्य सुवर्णं य एवमेतत्साम्नः सुवर्णं वेद तस्य हैतस्य साम्नो यः प्रतिष्ठां वेद प्रतिहतिष्ठति तस्य वै वागेव प्रतिष्ठा वाचिः खल्वेष एतत् प्राणः प्रतिष्ठितो गीयतेन्न इत्युहैकाहुः अथातः पवमाना नामेवाभ्यारोहः स वै खलु प्रस्तोता सामप्रस्तौति स यत्र प्रस्तूयात्तदेतानि जपेदसतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मामृतं गमयेति स यदाह सतो मा सद्गमयेति मृत्युर्वा असत्सदमृतं मृत्योर्मामृतं गमयामृतं मा कुर्वीत्येवैतदाह गमयामृतं मा कुर्वीत्येवैतदाह मृत्योर्मामृतं गमयेति नात्र तिरोहितमिवास्त्यथ यानि तराणि स्तोत्राणि तेष्वात्मने मनिन्नाद्यमागायेत् तस्मादूतेषु वरं वृणीत यं कामं कामयेत तगं स एष एवं विदुद्गातात्मनेवायजमानाय वायं कामं कामयते तमागायाति तदैतद्लोकचिदेव
न हैवालोक्यताया आशास्ति य एवमेतत् सामवेद आत्मैवेदमग्र आसीत् पुरुषविधस्सोऽन्वीक्ष्य नान्यदात्मनो पश्यत्सोऽहमस्मीत्यग्रे व्याहरत्ततोऽहन्नामाभवत्तस्मादप्येतर्ह्या मन्त्रितोऽहमयमित्येवाग्र उक्त्वाथान्यन्नाम प्रब्रूते यदस्य भवति स यत्पूर्वोऽस्मात् सर्वस्मात् सर्वान् पाप्मन औषत् तस्मात् पुरुषोऽशतीह वै स तं योऽस्मात् पूर्वो बुभूषति य एवं वेद सो बिभेत् तस्मादेकाकी बिभेति सहायमीक्षां चक्रे यन्मदन्यन्नास्ति कस्मान्नो बिभेमीति तथैवास्य भयं वीयाय कस्माद्ध्यभेक्षद्वितीयाद् वै भयं भवति स वै नैव रेमे तस्मादेकाकी न रमते सुद्वितीयमैच्छत् सहैतावानास यथा स्त्रीपुमागंसौ सम्परिष्वक्तौ स इममेवात्मानं द्वेधा पातयत् ततः पतिश्च पत्नी चाभवताम् तस्मादिदमर्धभृगलमिव स्व इति स्माह याज्ञवल्क्यस्तस्मादयमाकाशस्त्रिया पूर्यत एव तागं समभवत्ततो मनुष्या अजायन्त सोऽहेयमीक्षां चक्रे कथं नो मात्मनैव जनयित्वा सम्भवति हन्त तिरोसानीति सा गौरववदृशभवेत् इतरस्तागं समेवाभवत्ततो गावो जायन्त वडवेतराभवदश्ववृषैतरो गर्दभीतरा गर्दभैतरस्तागं समेवाभवत्तत एकशफमजायता जेतराभवद्वस्त इतरो विरितरामेशैतरस्तागं समे वाभवत्ततो जावयो जायन्त एवमेव यदिदं किञ्च मिथुनमापि पीलिकाभ्यस्तत्सर्वमसृजत सोऽवेदहं वावसृष्टिरस्म्यहं हीदगं सर्वं सृक्षीति ततः सृष्टिरभवत् सृष्ट्यागं हास्यैतस्यां भवति य एवं वेद अथेत्यभ्यमन्थत्स मुखाच्च योनेर्हस्ताभ्यां चाग्निमसृजत तस्मादेतदुभयमलोमकमन्तरतो लोमका हि योनिरन्तरतस्तद्यदिदमाहुरमुं यजामं यजेत्येकैकं देवमेतस्यैव सा विसृष्टिरेष ऊह्येव सर्वे देवता अथ यत्किञ्चेदमार्द्रं तद्रेतसोऽसृजत तदु सोमैतावद्वा इदगं सर्वमन्नं चैवान्नादश्व सोम एवान्नमग्निरन्नादस्सैषा ब्रह्मणोति सृष्टिर्य श्रेयसो देवान् सृजताथ यन्मर्त्यस्सन्नमृतान् सृजत तस्मादतिसृष्टिरतिसृष्ट्यागं हास्यैतस्यां भवति य एवं वेद तद्धेदं तर्ह्यव्याकृतमासीत् तन्नामरूपाभ्यामेव व्याक्रियतासौ नामायमिदगं रूप इति तदिदमप्येतर्हि नामरूपाभ्यामेव व्याक्रियते सौ नामायमिदगं रूप इति स एष इह प्रविष्ट आनकाग्रेभ्यो यथा क्षुरधाने वाहितः स्याद्विश्वम्भरो वा विश्वम्भरकुलाये तं न पश्यन्त्यकृत्स्नो हि स प्राणन्नेव प्राणो नाम भवति वदन् वाक् पश्यन् चक्षुः शृण्वन् श्रोत्रं
मन्वानो मनस्तान्यस्यैतानि कर्मनामान्येव योत एकैकमुपास्ते न स वेदा कृत्स्नो येष्योत एकैकेन भवत्यात्मेत्येवोपासीतात्र ये ते सर्व एकं भवन्ति तदेतत्पदनीयमस्य सर्वस्य यदयमात्मानेन ये तत्सर्वं वेद यथाह वै पदेनानुविन्दे देवं कीर्तिकं श्लोकं विन्दते य एवं वेद तदेतत्प्रेयः पुत्रात् प्रेयो वित्तात् प्रेयोऽन्यस्मात् सर्वस्मादन्तरतरं यदयमात्मा स योऽन्यमात्मनः प्रियं ब्रुवाणं ब्रूयात् प्रियगं रोत्स्यतीतीश्वरोह तथैव स्यादात्मानमेव प्रियमुपासीत स य आत्मानमेव प्रियमुपास्ते न हास्य प्रियं प्रमायुकं भवति तदाहुर्यद्ब्रह्मविद्यया सर्वं भविष्यन्तो मनुष्या मन्यन्ते किमु तद्ब्रह्मा वेद्यस्मात् तत्सर्वमभवदिति ब्रह्म वा इदमग्रासीत्तदात्मानमेवावेदहं ब्रह्मास्मीति तस्मात् तत्सर्वमभवत्तद्यो यो देवानां प्रत्यबुध्यत स एव तदभवत्तथर्षीणां तथा मनुष्याणां तथैतत् पश्यन् ऋषिर्वामदेवः प्रतिपेदेऽहं मनुरभवगं सूर्यश्चेति तदिदमप्येतर्हि य एवं वेदाहं ब्रह्मास्मीति स इदगं सर्वं भवति तस्यः न देवाश्च न भूत्या ईशतात्मा येषागं स भवत्यथ योन्यां देवतामुपास्तेऽन्योऽसावन्योऽहमस्मीति न स वेद यथा पशुरेव गंस देवानां वृथा वै बहवः पशवो मनुष्यं भुज्युरेवमेकैकः पुरुषो देवान् भुनक्त्येकस्मिन्नेव वशावादीयमाने प्रियं भवति किमु बहुषु तस्मादेषां तन्न प्रियं यदेतन्मनुष्या विद्युः ब्रह्म वा इदमग्रासीदेकमेव तदेकगं सन्नाव्यभवत् तच्छ्रेयोरूपमत्यसृजत क्षत्रं यान्येतानि देवत्रात् क्षत्राणीन्द्रो वरुणः सोमो रुद्रः पर्जन्यो यमो मृत्युरीशानेति तस्मात् क्षत्रात् परं नास्ति तस्मात् ब्राह्मणक्षत्रियमधस्तादुपास्ते राजसूये क्षत्र एव तद्यशो दधाति सैषा क्षत्रस्य योनिर्यद्ब्रह्म तस्माद्यद्यपि राजा परमतां गच्छति ब्रह्मैवान्तत उपनिश्रयति स्वां योनिं यो येन गंहिनस्ति स्वागं स योनिमृच्छति स पापीयान् भवति यथा श्रेयागं स गंहि गंसित्वा स नैव व्यभवत् विषमसृजत यान्येतानि देव जातानि गणश आख्यायन्ते वसवो रुद्रा आदित्या विश्वे देवा मरुत इति स नैव व्यभवत् शौद्रं वर्णमसृजत पूषणमियं वै पूषेयगं हीदगं सर्वं पुष्यति यदिदं किञ्च स नैव व्यभवत् तच्छ्रेयोरूपमत्यसृजत धर्मं तदेतत्क्षत्रस्य क्षत्रं यद्धर्मस्तस्माद्धर्मात् परं नास्त्यथो अबलीयान् बलीयागं समाशगंसते धर्मेण यथा राज्ञैवं यो वै स धर्मः सत्यं वै तस्मात् सत्यं वदन्तमाहुर्धर्मं वदतीति धर्मं वा वदन्तगं सत्यं वदति चेतद्ध्येवैतदुभयं भवति तदेतद्ब्रह्म क्षत्रं विच्छुद्रस्तदग्निनैव देवेषु ब्रह्माभवत् ब्राह्मणो मनुष्येषु क्षत्रियेण क्षत्रियो
वैश्येन वैश्यशूद्रेण शूद्रस्तस्मादग्नवेव देवेषु लोकमिच्छन्ते ब्राह्मणे मनुष्ये श्वेताभ्यागं हि रूपाभ्यां ब्रह्मा भवदथयो हवास्माल्लोकात् स्वं लोकमदृष्ट्वा प्रैति स एनमविदितोऽनुभुनक्ति यथा वेदो वा ननुक्तोऽन्यद्वा कर्म कृतं यदि हवा अप्यनेवं विन्महत् पुण्यं कर्म करोति तदास्यान्ततः क्षीयत एवात्मानमेव लोकमुपासीत स य आत्मानमेव लोकमुपास्ते न हास्य कर्म क्षीयते यस्माद्ध्येवात्मनो यद्यत् कामयते तत्तत् सृजते अथो अयं वा आत्मा सर्वेषां भूतानां लोकस्य युज्जुहोति यद्यजते तेन देवानां लोकोऽथ यदनुभूते तेन ऋषीणामथ यत्पितृभ्यो निपृणाति यत्प्रजामिच्छते तेन पितॄणामथ यन्मनुष्यान् वासयते यदेभ्योषणं ददाति तेन मनुष्याणामथ यत्पशुभ्यस्तृणोदकं विन्दति तेन पशूनां यदस्य गृहेषु श्वापदावयागंस्यापिपीलिकाभ्य उपजीवन्ति तेन तेषां लोको यथा वै स्वायलोकायारिष्टिमिच्छेदेवगं हैवं विधे सर्वाणि भूतान्यरिष्टिमिच्छन्ति तद्वा एतद्विदितं मीमांसितम् आत्मैवेदमग्रासीदेक एव सोऽकामयत जायामे स्यादथ प्रजायेयाथ वित्तं मे स्यादथ कर्म पूर्वीयेत्येतावान् वै कामो नेच्छंश्चनातो भूयो विन्देतत्तस्मादप्येतर्ह्येकाकी कामयते जायामे स्यादथ प्रजायेयाथ वित्तं मे स्यादथ कर्म कुर्वीयेति स यावदप्येतेषामेकैकं न प्राप्नोत्यकृत्स्नैव तावन्मन्यते तस्य कृत्स्नतामनैवास्यात्मा वाग्जाया प्राणः प्रजा चक्षुर्मानुषम् वित्तं चक्षुषाहि तद्विन्दते श्रोत्रं दैवगं श्रोत्रेण हि तच्छृणोत्यात्मैवास्य कर्मात्मना हि कर्म करोति स एष पाङ्क्तो यज्ञः पाङ्क्तः पशुः पाङ्क्तः पुरुषः पाङ्क्तमिदगं सर्वं यदिदं किञ्च तदिदगं सर्वमाप्नोति य एवं वेद यत्सप्तान्नानि मेधया तपसा जनयत् पिता एकमस्य साधारणं द्वे देवान् भाजयत त्रीण्यात्मने कुरुत पशुभ्य एकं प्रायच्छत तस्मिन् सर्वं प्रतिष्ठितं यच्च प्राणिति यच्च न कस्मात्तानि न क्षीयन्तेद्यमानानि सर्वदा यो वैतामक्षितिं वेद सोन्नमत्ति प्रतीकेन स देवानपि गच्छति स ऊर्जमुपजीवतीति श्लोकाः यत्सप्तान्नानि मेधया तपसा जनयत्पितेति मेधया हि तपसा जनयत्पितैकमस्य साधारणमितीदमेवास्य तत्साधारणमन्नं यदिदमद्यते स एतदुपास्ते न स पाप्मनो व्यावर्तते मिश्रगं ह्येतद्वै द्वे देवान् भाजयतीति हुतं च प्रहुतं च तस्माद्देवेभ्यो जुह्वति च जुह्वत्यथो आहुर्दर्शपूर्णमासाविति तस्मान्निष्ठीयाजुकः स्यात् पशुभ्य एकं प्रायच्छदिति तत्पयः पयो ये वाग्रे मनुष्याश्च पशवश्चोपजीवन्ति तस्मात् कुमारं जातं घृतं वै वाग्रे प्रतिलेहयन्ति स्तनं वा नूधापयन्त्यथ वत्सं जातमाहुर
तृणादैति तस्मिन् सर्वं प्रतिष्ठितं यच्च प्राणिति यच्च नेति पयसेहीदगं सर्वं प्रतिष्ठितं यच्च प्राणिति यच्च न तद्यदिदमाहुः संवत्सरं पयसा जुह्वदप पुनर्मृत्युं जयतीति न तथा विद्याद्य दहरेव जुहोति तदहः पुनर्मृत्युमपजयत्येवं विद्वान् सर्वगं हि देवेभ्योऽन्नाद्यं प्रयच्छति कस्मात् तानि न क्षीयन्ते द्यमानानि सर्वदेति पुरुषो वा अक्षिते स हीदमन्नं पुनः पुनर्जनयते यो वैतामक्षितिं वेदेति पुरुषो वा अक्षिति स हीदमन्नं धिया धिया जनयते कर्मभिर्यत्तैनं कुर्यात् क्षीयेत सोन्नमत्ति प्रतीकेनेति मुखं प्रतीकं मुखेनेत्येतत्सदेवानपि गच्छति स ऊर्जमुपजीवतीति प्रशगंसा त्रीण्यात्मने कुरुतेति मनोवाचं प्राणं तान्यात्मने कुरुतान्यत्र मना अभूवं नादर्शमन्यत्र मना अभूवं नाश्रौषमिति मनसा येव पश्यति मनसा शृणोति कामः संकल्पो विचिकित्सा श्रद्धा श्रद्धा धृतिरधृतिर्धीर्धीर्भीरित्येतत् सर्वं मन एव तस्मादपि पृष्ठत उपस्पृष्टो मनसा विजानाति यः कश्च शब्दो वागेव सैषा यन्तमायत्तैषा हीनः प्राणोपानो व्यानो दानः समानो न इत्येतत् सर्वं प्राण एवैतन्मयो वा अयमात्मा वाङ्मयो मनोमयः प्राणमयः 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 त्रयो लोका एत एव वागेवायं लोको मनोऽन्तरिक्षलोकः प्राणोऽसौ लोकः त्रयो वेदा एत एव वागेवर्ऋग्वेदो मनो यजुर्वेदः प्राणः सामवेदः देवाः पितरो मनुष्या एत एव वागेव देवा मनः पितरः प्राणो मनुष्याः पिता माता प्रजयित एव मन एव पिता वाङ्माता प्राणः प्रजा विज्ञातं विजिज्ञास्यमविज्ञातमेत एव यत्किञ्च विज्ञातं वाचस्तद्रूपं वाघी विज्ञाता वागेनं तद्भूत्वावति यत्किञ्च विजिज्ञास्यं मनसस्तद्रूपं मनो हि विजिज्ञास्यं मन एनं तद्भूत्वावति यत्किञ्चाविज्ञातं प्राणस्य तद्रूपं प्राणो यविज्ञातः प्राण एनं तद्भूत्वावति तस्यैवाचः पृथिवी शरीरं ज्योतिरूपमयमग्निस्तद्यावत्येव वाक्तावती पृथिवी तावानयमग्निः अथैतस्य मनसो द्यौश्शरीरं ज्योतिरूपमसावादित्यस्तद्यावदेव मनस्तावती द्यौस्तावानसावादित्यस्तौ मिथुनगं समैतां ततः प्राणो जायत स इन्द्रः स एषो सपत्नो द्वितीयो वै सपत्नो नास्य सपत्नो भवति य एवं वेद अथैतस्य प्राणस्यापःशरीरं ज्योतिरूपमसौ चन्द्रस्तद्यावानेव प्राणस्तावत्यापस्तावानसौ चन्द्रस्त एते सर्व एव समाः सर्वेऽनन्तास्य यो हैतानन्तवत उपास्तेऽन्तवन्तगं सलोकं जयत्यथ यो हैताननन्तानुपास्तेऽनन्तगं सलोकं जयति स एष संवत्सरः प्रजापतिः षोडशकलः तस्य रात्रय एव पञ्चदशकला ध्रुवैवास्य षोडशी कला स रात्रिभिरेव च पूर्यते च क्षीयते सोमावास्यागं रात्रिमेतया षोडश्या कलया सर्वमिदं प्राणभूभृदनुप्रविश्य ततः प्रातर्जायते तस्मादेतागं रात्रिं प्राणभृतः प्राणं न
विच्छिन्द्यादपि कृकलासस्यैतस्या एव देवतायापचित्यै यो वै स संवत्सरः प्रजापतिः षोडशकलोऽयमेव स योऽयमेवं वित्पुरुषस्तस्य वित्तमेव पञ्चदशकलात्मैवास्य षोडशी कला स वित्तेनैवाच्च पूर्यते च क्षीयते तदेतन्नभ्यं यदयमात्मा प्रधिर्वित्तं तस्माद्यद्यपि सर्वज्ञानिं जीयतात्मना चेज्जीवति प्रधिनागादित्येवाहुः अथ त्रयो वावलोका मनुष्यलोकः पितृलोको देवलोक इति सोऽयं मनुष्यलोकः पुत्रेणैव जय्यो नान्येन कर्मणा पितृलोको विद्यया देवलोको देवलोको वै लोकानागं श्रेष्ठस्तस्माद्विद्यागं प्रशगं सन्ति अथातः सम्प्रतिर्यदा प्रैष्यन्मन्यतेऽथ पुत्रमाह त्वं ब्रह्म त्वं यज्ञस्त्वं लोक इति स पुत्रः प्रत्याहं यज्ञोऽहं लोक इति यद्वै किञ्च नोक्तं तस्य सर्वस्य ब्रह्मेति कथा ये वैके च यज्ञास्तेषागं सर्वेषां यज्ञैत्येकथा ये वैके च लोकास्तेषागं सर्वेषां लोक इत्येकतैतावद्वा इदगं सर्वमेतन्मा सर्वगं सन्नयमितो भुनजतीति तस्मात् पुत्रमनुशिष्टं लोक्यमाहुस्तस्मादेन मनुषा सति स यदैवं वित्तस्माल्लोकात् प्रैत्यथैभिरेव प्राणैः सह पुत्रमाविशति स यद्यनेन किञ्चिदक्ष्णया कृतं भवति तस्मादेनगं सर्वस्मात् पुत्रो मुञ्चति तस्मात् पुत्रो नाम स पुत्रेणैवास्मिन् लोके प्रतितिष्ठत्यथैनमेते दैवाः प्राणा अमृता आविशन्ति पृथिव्यै चैनमग्निश्च दैवी वागाविशति सा वै दैवी वाग्यया यद्यदेव वदति तत्तद्भवति दिवश्चैनमादित्याच्च दैवं मनाविशति तद्वै दैवं मनो येनानन्द्येव भवत्यथो न शोचति अद्भ्यश्चैनं चन्द्रमसश्च दैवः प्राण आविशति स वै दैवः प्राणो यः सञ्चरगंश्च न व्यथतेऽथो न रिष्यति स एवं वित् सर्वेषां भूतानामात्मा भवति यथैषां देवतैवगं स यथैतां देवतागं सर्वाणि भूतान्यवन्त्येवगं हैवं विदगं सर्वाणि भूतान्यवन्ति यदुकिञ्चेमाः प्रजाः शोचन्त्यमैवासां तद्भवति पुण्यमेवामुं गच्छति न ह वै देवान् पापं गच्छति अथातो व्रतमीमागं सा प्रजापतिर्ह कर्माणि ससृजे तानि सुष्टान्यन्योन्येन स्पर्धन्त वदिष्याम्येवाहमिति वाग्दध्रे द्रक्ष्याम्यहमिति चक्षुश्रोष्याम्यहमिति श्रोत्रमेव मन्यानि कर्माणि यथा कर्म तानि मृत्युश्रमं भूत्वोपयेमे तान्याप्त्वा मृत्युरवारुन्ध तस्मात् श्राम्यत्येव वाक् श्राम्यति चक्षुश्राम्यति श्रोत्रमथेममेव नाप्नोद्योऽयं मध्यमः प्राणस्तानि ज्ञातुं दध्रिरेयं वै न श्रेष्ठो यः सञ्चरगंश्च न व्यथतेऽथो न रिष्यति हन्तास्येव सर्वे रूपमसामीति तैतस्यैव सर्वे रूपमभवंस्तस्मादेत एतेनाख्यायन्ते प्राणा इति तेन हवाव तत्कुलमाचक्षते यस्मिन् कुले भवति य एवं वेद यौ हैवं विदा स्पर्धते नुशुष्यत्यनुशुष्य
ह्यैवान्ततो म्रियत इत्यध्यात्मम् अथाधिदैवतं ज्वलिष्याम्येवाहमित्यग्निर्दध्रे तप्स्याम्यहमित्यादित्यो भास्यामहमिति चन्द्रमा एवमन्या देवता यथा दैवतकं स यथैषां प्राणानां मध्यमः प्राण एवमेतासां देवतानां वायुर्लोचन्ति हन्या देवता स वायुः सैषा नस्तमिता देवता यद्वायुः। अथ एष श्लोको भवति यतश्चोदेति सूर्योऽस्तं यत्र च गच्छतीति प्राणाद्वा एष उदेति प्राणेस्तमेति तं देवाश्चक्रिरे धर्मगं स एवाद्य स उष्व इति यद्वा एते मूर्ह्यध्रियन्त एतदेवाप्यद्य कुर्वन्ति तस्मादेकमेव व्रतं चरेत् प्राण्याच्चैवापान्याच्च नेन्मा पाप्मा मृत्युराप्नुवदीति वदिति यद्युच्चरेत् समापिपयिष्येत्तेनो एतस्यै देवतायै सायुज्यगं स लोकतां जयति। त्रयं वा इदं नाम रूपं कर्म तेषां नाम्ना वागित्येतदेषामुत्थमतो हि सर्वाणि नामान्युत्तिष्ठन्ति एतदेषागं सामैतद्धि सर्वैर्नामभिः सममेतदेषां ब्रह्मैतद्धि सर्वाणि नामानि बिभर्ति। अथ रूपाणां चक्षुरित्येतदेषामुत्थमतो हि सर्वाणि रूपाण्युत्तिष्ठन्त्येतदेषागं सामैतद्धि सर्वैरूपैः सममेतदेषां ब्रह्मैतद्धि सर्वाणि रूपाणि बिभर्ति। अथ कर्मणामात्मेत्येतदेषामुत्थमतो हि सर्वाणि कर्माण्युत्तिष्ठन्त्येतदेषागं सामैतद्धि सर्वैः कर्मभिः सममेतदेषां ब्रह्मैतद्धि सर्वाणि कर्माणि बिभर्ति। तदेतत्त्रयगं तदेकमयमात्मा रथ्मो एकः सन्नेतत्त्रयं तदेतदमृतगं सत्येनच्छन्नं प्राणो वा अमृतं नाम रूपे सत्यं ताभ्यामयं प्राणश्छन्नः। इति षष्ठं ब्राह्मणम् इति बृहदारण्यकोपनिषदि प्रथमोऽध्यायः।